ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। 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 ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः।
श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ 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 श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ
श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः। ॐ श्रीं हिरण्यगर्भाय अवक्तरूपिणे नमः।